अमृतं पूरयित्वा धान्यानि निक्षिप्य क्षीरेण प्रक्षाल्य शतंलो अम्बधामानि सहस्रपटवोरुहाः अभाषतक्रतुपरपश्चादयमानाः अश्वत्थेवो नशनं वर्णेवो वत्सिकृता प्रस्तुष्यते धिषग्रक्षोहामि वदातनः यत्र जन्नामवो माताभायो यज्ञस्थलं कृत्या ताः सर्वा औषधे संविधाना इदं मे प्रावतावतः पुष्पष्मा भगोरुपः यास्तातस्थरात्मानन्या आविशस्परिपुरः तास्ते यक्ष्मं विबाधन्तदातये या फलनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसोदास्तानो मञ्जयपरि यन्दीवमश्नवामहे मनुष्यात् पूरुषः याक्षुदूरं परागणादरम् ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तमूढ तेन आवह बभूवा यत्कामास्ते दुःखमस्तन्नोस्तवयत्तस्यामपतयोरयीणाम् हरः यमाय सोममिति दक्षिणस्याम् कविः यमगोहादयस्वा इमं मे वर्णदत्तायामि प्रतीस्याम् इमं मे वर्णश्रुते हवमत्यासुरुणयात् कामवस्किरात् तेन गोसोमोर्वन्दमाशको सोमो वीरं कर्मण्यं ददातु साधन्यं विदध्यगो सफेयं विदश्रवणयो ददः तस्मै शिवेन माचक्षुजावस्करावशिवयातनवोपस्पृशदपदं मे सर्वागो अग्निगोरप्सुषदो हवे भोमयुवत्सो बलमोदो अनुधत्ता पवमानस्तु वर्धनः पवित्रेण विदर्शनिः यः पोतः यत्ते पवित्रमत्युषि अग्निः विदधमन्दरात् ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्यै बह्वी सर्वा वेदवृक्षाः तयामदन्तस्वधमास्येषु वयज्ञस्यामपतयोरयीणां वैश्वानरोरग्निभिर्मापुनातो वातः प्राणेन शिरोमयो भूः या वा पृथिवी पयसा वयोभिः अतापरीज्ञे मापुनायेन देव येनापो दिव्यङ्गजः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमाने रथ्येति ऋषभिसंहृतगोरसं सर्वगोसभूतमश्नाति स्वरितं मातरिश्वना पावमानेर्यो अध्येति ऋषभिसंहृतगोरसं तस्मै सरस्वती दुहे क्षीरगोधर्तिर्मधोदकं पावमास्वत्यजनेः सुसुधाहि पयस्वतीः ऋषभिसंहृतो रसः ब्राह्मणे स्मृतगोहितं पावमानेर्दिशन्तः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनङ्गमा प्राजापत्यं पवित्रं सदाद्या इंद्रस्वमेते सहमापनातो सोमस्वत्यावरणसमीक्ष्या यमो राधा ब्रह्मणाभिपुरातुमा जातवेदा मोर्जयन्त्या पुनातो मध्ये ब्रह्माणं प्रजापतिं हिरण्यगर्भं चतुर्मुखं प्रमावाहयामि शतक्रमावाहयामि शतीपतिमावाहयामि स्थापयामि बोधयामि दक्षिणस्यां यमं वैवस्वतं पितृपतिं धनुराजम् ओं भोः यममावाहयामि ओं भुवः वैवस्वतमावाहयामि स्थापयामि बोधयामि प्रतीच्यां वरुणं प्रचेतसम् अपापतिं गुरूपिणम् ओं भोः वरुणमावाहयामि ओं भुवः प्रचेतां शुचिनं निशाकरं चन्द्रं सोमम् ओं भोः शशिनमावाहयामि ओं भुवः निशाकरमावाहयामि चन्द्रमावाहतु केवलः मावाहयामि स्थापयामि पूजयामि अग्निन्दोतं वृणीमहे होदारं विश्ववेदसम् अग्नियज्ञप्रदम् अस्मिन् दिक्पालकमावाहयामि स्थापयामि बोधयामि यमाय सोमगोसं यमाय भोगा हरिः यमगोह युक्तावत्सत्युक्तदोत यमन् यत्रागजीवते जाताय निष्यमानाञ्च अमृते भक्ते प्रतिष्ठिताम् यस्य पुनः प्राणनिहनो भवन् यः पश्येम सूर्यमक्षरं तन्मते प्रलयानुस्मृति प्राणामृतमापः प्राणानेव यथा स्थानमपक्वयते नाथयावत्तोजावगानकं तावत्तं प्रेति भावेन सन्निधिं कुरु साक्षादात्मा श्रीज्ञं स्वाहा भवन्तो वरदा भवन्तो सुमुखाः भवन्तो प्रसन्ना भवन्तो स्थिरासनानि कुर्वन्तु स्वाहाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतम्
ओम शांति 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 गणपतये नमः तांबूलं समर्पयामि तांबूलचर्वणानन्तरं शुद्ध आगमनं अघोरेभ्य इति नीराजनम् सर्वेभ्यः सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः नीराजनं दर्शयामि नीराजनानन्तरं शुद्धात्मनं समर्पयामि नमस्करोमि नमः पार्वतीपतये हर हर महादेव हर ओम धाता धातॄणां भुवनस्य यत्पतिर्देवनो सवितारमहमादिशाहम् इमं यज्ञमश्विनोभां समर्पयामि आत्म प्रदक्षिण नमस्कारान् समर्पयामि छत्रमाचारयामि चामराभ्यां वेदयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलितानारोहयामि अश्वानारोहयामि गदानारोहयामि समन्तराजोपचार शक्त्योपचार भक्त्योपचार पूजा समर्पयामि नामोपूजा त्रयादिशो न्यूनं सम्पूर्णता सत्योपत्ते मन्त्रहीनं क्रियाहीनं एतत्फलं परमेश्वरार्पणमस्तु లోపల ఊగిన ఊడ్చిరా జర ఎన్న పసుపు ఈ గుంజల కంట కొంచెం పసుపు ఒక ప్లేట్ లో పసుపు కలుపుకో श्री परमेश्वर प्रीति अर्थ धर्मग्लान्य धर्माभ्युत्थान निवृत्ति पूर्वक धर्म संस्थापन द्वारा प्राणी सद्भाव कल्याण सिद्धि अर्थ श्रीमान श्रीमताः गोत्रम श्रीमान पगड़ीपाल गोत्रः वेंकटय्य नामधेयः धर्मपत्न्याः तमन् नामधेयस्य मनस्वी नामधेयायाः आयुष्याभिवृद्धि अर्थं शुद्ध पंचाक्षरी गोत्रः शिवाजी नामधेयः धर्मपत्न्याः इंदिराबाई नाम धर्मपत्नी समेतः परमेश नामधेय मणिवर्धन रेड्डी नामधेयस्य मिथुला रेड्डी नामधेयस्य सह कुटुंबस्य आयुष्याभिवृद्धि अर्थं गोकिका अस्माकं सह कुटुंबानां योग क्षेम स्थैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्धि अर्थं सांग सपरिवार मुत्यालम्म स्वरूप पोचगुण देवता संपूर्ण अनुग्रह कटाक्ष सिद्धि अर्थं पोचगुण देवता प्रसादेन अस्मिन् निवसित ग्रामाणाम् अस्मिन् ग्रामे सर्वे भक्तजनानां
ఆయుష్య అభివృద్ధి అర్థం పోచమ్మ దేవత ప్రసాదేన మమ గ్రామే నివృత్తి ద్వారా పోచమ్మ దేవత సంపూర్ణ అనుగ్రహ కటాక్ష సిద్ధి అర్థం. మీ దగ్గర ఉన్న వరి పేలాలు తీసుకొని దాంట్లో వేసిన పడల్లా ఇదం నమమ ముందు పెట్టేసుకోండి. మీ ఇష్టం ఉన్నప్పుడు వేయకూడదు. అయ్యగారు నెయ్యి ఎప్పుడేస్తాడో అప్పుడు స్వాహ అనంగా స్వాహ శబ్దం వినిపించగానే వేయాలి. అందరు కూడా ఇదం నమమ. అగ్నిదేవుడు ఎలా ఉన్నాడు? మనకు తెలిసిన అగ్ని ఎలా ఉన్నాడు? మనకు తెలిసిన అగ్ని ఇలా ఉన్నాడు. అమ్మవారు ప్రతిష్ఠ చేసినాం. అగ్నికి అమ్మవారికి ఏం సంబంధం? అగ్నిదేవుడు ఎలా ఉన్నాడు? మనకు తెలిసిన అగ్నిదేవుడు ఇలా ఉన్నాడు. ఎలా ఉన్నాడంటే అగ్నిదేవుడు ఎలా ఉన్నాడంటే సప్త హస్తః, ఆయనకి 7 చేతులు ఉన్నాయంట. చతుశృంగః, 4 కొమ్ములు ఉన్నాయంట. సప్త జిహ్వాః, 7 నాలుకలు ఉన్నాయంట. ద్విశీర్షకః, 2 తలకాయలు ఉన్నాయంట. త్రిపాద ప్రసన్న వదనః, 3 పాదాలతోనే ఎప్పుడు చిరుమందహాసంతో ఉంటాడంట. సుఖాసీనః, శుచిస్మితః, శుచి శుభ్రాలతో ఉంటాడంట. స్వాహాంతు దక్షిణే పార్శ్వే దేవీం వామే స్వధాన్ తథా, ఆయనకి 2 భార్యలంట. స్వాహాదేవి కుడివైపు, స్వధాదేవి ఎడమవైపు ఉన్నారంట. దేవతా కార్యాలు, ఇప్పుడు దేవతా కార్యం కదనే అంతా స్వాహాదేవి ద్వారా అర్పణ చేస్తాం. పితృకార్యాలు పెద్దలకు చేసేటప్పుడు అక్కడ స్వధాదేవి ద్వారా అర్పణ చేస్తాం. అలాగే 7 చేతుల్లో 7 ఆయుధాలు కూడా ఉన్నాయంట. ఏంటివైన ఆయుధాలు? ఆ 2 కర్రలు, కుడివైపు 4 చేతులు, ఎడమవైపు 3 చేతులు ఉన్నాయి. బిభ్రత్ అంటే ఇది. బిభ్రత్ దక్షిణ హస్తయిస్తూ శక్తిమన్నం శృచం శృవం. బిభ్రతు అంటే గొడ్డలి. ఈ 2 కర్రలు ఒక పాత్ర కుడివైపునాయంట. తోమరం యజనం వామైర్ ఘృత పాత్రంత ధారయన్. తోమరం అంటే సాయిబాబా ముందు వింజామరం ఊపుతాం కదా, వింజామరము, విసనకర్ర, నెయ్యి గిన్నె ఎడమ చేతిలో ఉన్నాయంట. ఇవన్నీ ఆయన ఆయుధాలంట. తోమరం యజనం వామైర్ ఘృత పాత్రంత ధారయన్. మేషారూఢం, మనకు పెద్ద పెద్ద వాహనాలు ఉన్నట్టు అగ్నిదేవుడికి కూడా ఉన్నాయంట. ఏంటిది ఆయన వాహనం? మేక ఆయన వాహనం అంట. మేషారూఢం జటాబద్ధం గౌరవర్ణం, మనకి రంగులు ఉన్నట్టు ఆయనకు కూడా రంగు ఉందంట. ఆయనకున్నట్టు మనకున్నది, మనకున్నట్టు ఆయనకు కాదు. ఆయన ఏం రంగులో కనిపిస్తున్నాడు? బంగారు వర్ణంలో కనిపిస్తున్నాడు. గౌరవర్ణం మహోజసం ధూమ్రధ్వజం, ఆయనకి జెండా కూడా ఉందంట. ఏంటిది ఆయన జెండా? ధూపము ఆయన జెండా అంట. లోహితాక్షం, ఆయనకి కళ్ళు కూడా ఉన్నాయంట. ఏంటివి ఆయన కళ్ళు? నిప్పు కణికలు ఆయన కళ్ళంట. సప్తార్చి సర్వకామదం, ఈ రకంగా అగ్నిని ఎవరైతే పూజిస్తారో అర్చిస్తారో కోరిన కోరికలన్నీ నెరవేరుస్తారంట. ఇలా ఉన్న అగ్నికి నమస్కారం చేసుకుంటూ అమ్మవారికి సమర్పణ చేస్తున్నాం. ఓం నమః. ఓం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేదసాదనం స్వాహా. ఓం గణానాం స్వాహా. కవింకవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేదసాదనం స్వాహా. ఓం గణానాం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేదసాదనం స్వాహా. కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేదసాదనం స్వాహా. కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేదసాదనం స్వాహా. ఓం గణానాథిభిः సేదసాదనం స్వాహా. కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేదసాదనం స్వాహా. ఓం గణానాం గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేదసాదనం స్వాహా. గణపతిం శృణ్వన్నోతిభిः సేదసాదనం స్వాహా. గణానాం గణపతిం హవామహే కవిం నోతిభిः సేదసాదనం స్వాహా. గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేదసాదనం స్వాహా. నోతిభిः సేదసాదనం స్వాహా. గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేదసాదనం స్వాహా. గణపతిం హవామహే కవిం
कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा त्वा गणपतिगो हवामान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनस्य स्वाहा गणपतिगो हवामहे कविं
कविङ्गवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा ॐ गणानात्वा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा गणपतिगो हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिः सेतुसादनम् स्वाहा व्रातपतये नमो गणपतये नमः प्रमथपतये श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायै गदन्ताय विघ्नविनाशिने शुभसदाय नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायै गदन्ताय विघ्नविनाशिने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये रायै गदन्ताय विघ्नविनाशिने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायै गदन्ताय विघ्नविनाशिने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायै गदन्ताय विघ्नविनाशिने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायै गदन्ताय विघ्नविनाशिने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायै गदन्ताय विघ्नविनाशिने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायै गदन्ताय विघ्नविनाशिने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायै गदन्ताय विघ्नविनाशिने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायै गदन्ताय विघ्नविनाशिने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा
श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय गन्धाय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः स्वाहा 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 श्रीं ह्रीं क्लीं ग्लौं गणपतये वरदधर्मजनं मे वशमानय स्वाहा स्वाहा श्रीं ह्रीं क्लीं ग्लौं गणपतये स्वाहा स्वाहा
स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा लक्ष्मी गणपतये नमः ओम सर्वाणि दक्षत्येकपदे द्विपदेशा चतुष्पदे अष्टापदे नवपदे बभूवसे सहस्राक्षरा परमे व्योमन् स्वाहा गौरी विमाय सलिलानि दक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवसे सहस्राक्षरा परमे व्योमन् स्वाहा गौरी विमाय सलिलानि दक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवसे सहस्राक्षरा परमे व्योमन् स्वाहा गौरी विमाय सलिलानि दक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवसे सहस्राक्षरा परमे व्योमन् स्वाहा अष्टावधि नवदे बहुजे सहस्राक्षरा परमे व्योमन् स्वाहा ओम गौरी विमाय दक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टावधि नवदे बहुजे सहस्राक्षरा परमे व्योमन् स्वाहा ओम गौरी विमाय दक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टावधि नवदे बहुजे सहस्राक्षरा परमे व्योमन् स्वाहा द्विपदे सा चतुष्पदे अष्टावधि नवदे बहुजे सहस्राक्षरा परमे व्योमन् स्वाहा एकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवसे सहस्राक्षरा परमे व्योमन् स्वाहा दक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवदे बहुजे सहस्राक्षरा परमे व्योमन् स्वाहा गौरी विमाय गौरी विमाय सलिलानि दक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवदे बहुजे सहस्राक्षरा परमे व्योमन् स्वाहा गौरी विमाय सलिलानि दक्षत्येकपदे द्विपदे सा चतुष्पदे व्योमन् स्वाहा गौरी विमाय सलिलानि दक्षत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवसे सहस्राक्षरा परमे व्योमन् स्वाहा गौरी पदे स्वाहा वास्तवस्पदे प्राणिजाने यस्मात् स्वावेशो हनमेवो भवानः यत्रेव हे प्राणिदण्डादिजस्वजन्नये द्विपदे शब्दस्पदे स्वाहा दण्डादिजस्वजन्नये द्विपदे शब्दस्पदे स्वाहा वास्तवस्पदे शक्मया सभोसदाने सक्षीमहिरण्वयागाधपत्या आवाहक्षेमोदयोगे वरदाने सक्षीमहिरण्वयागाधपत्या आवाहक्षेमोदयोगे वरन्नोयुयप्पादस्मस्तभिस्तानः स्वाहा वास्तवस्पदे शक्मया सभोसदाने सक्षीमहिरण्वयागाधपत्या आवाहक्षेमोदयोगे वरन्नोयुयप्पादस्मस्तभिस्तानः स्वाहा
आवह क्षेमोदयोगे वरन्नो यूयम्मार स्वस्तिभिः सदा न स्वाहा अष्टमे चिन्मया सकोसदाने सक्षीमहे नन्वयागातमत्या आवह क्षेमोदयोगे वरन्नो यूयम्मार स्वस्तिभिः सदा न स्वाहा प्रतिनोदिशे स्वस्वाहा अस्मने प्रतरणोरमेधिगोभिरश्वेभिरिद्ध अजरासस्ते रक्षेस्यामभिदेव पुत्रान् प्रतिनोदिशे स्वस्वाहा अमीवहावास्तोष्पदे विश्वारूपाण्या विशन् सखा सुदेवयेधिर स्वाहा अष्पदे विश्वारूपाण्या विशन् सखा सुदेवयेधिर स्वाहा अमीवहावास्तोष्पदे विश्वारूपाण्या विशन् सखा सुदेवयेधिर स्वाहा कामस्वं मोहयित्वासुरा प्रदादृशे स्वाहा क्षेत्रस्य पदिना वजगं हृदयने वजदावसि कामस्वं पोषयित्वासनो मृडातीदृशे स्वाहा क्षेत्रस्य पदिना वजगं हृदयने वजदावसि कामस्वं पोषयित्वासनो मृडातीदृशे स्वाहा क्षेत्रस्य पदिना वजगं हृदयने वजदावसि कामस्वं वजदावसि कामस्वं पोषयित्वासनो मृडातीदृशे स्वाहा क्षेत्रस्य पदिना वजगं हृदयने वजदावसि कामस्वं पोषयित्वासनो मृडातीदृशे स्वाहा वजगं हृदयने वजदावसि कामस्वं पोषयित्वासनो मृडातीदृशे स्वाहा क्षेत्रस्य पदे मधुमन्तमूर्तिं धेनुर्नवजो अस्मासु दुक्ष्मा मधुश्चितं घृतमि वसुबोधमतस्य रत्पदयो मृडयन्त स्वाहा क्षेत्रस्य जुगायः समपादः तिष्ठन् श्रुताग्रे कुसुमाक्षतान् निक्षिप्य ॐ सप्तदे अन्ये सहितः सप्तजिह्वा सप्ताः गट्टि भजन्ति అందరూ కూడా అనండి అగ్నయే సప్తవతే ఇదం నమః అదిదేన్వమద్దుస్థాః అనుమతేన్వమద్దుస్థాః సరస్వతేన్వమద్దుస్థాః దేవ సవితః ప్రాసావి महारानी की तोचम्मा तल्ली माता की तोचम्मा तल्ली माता की तोचम्मा तल्ली माता की हर नमः पार्वतीपतये हर हर महादेव हर ओम जय शिव ओंकारा हर शिव ओंकारा ब्रह्मा विष्णु सदा शिव ब्रह्मा विष्णु सदा शिव अर्धांगी धारा ओम जय शिव ओंकार एकानन चतुरानन पंचानन राजे बोले पंचानन राजे हम शासन गरुड़ासन हम शासन गरुड़ासन वृषभान साजे ओम जय शिव ओम जय शिव ओंकार श्वेतांबर पीता
गोपिका वल्लभं जानकी नायकं रामचन्द्रं भजे हरे राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे राम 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 हरे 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 कृष्णा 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 हरे हरे आयतनवान् भवते अवश्यतपद आयतनं वेद आयतनवान् भवते अवश्यतपद आयतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनं आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनं आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद अपामायतनं वेद आयतनवान् भवति वत्सरो वा अपामायतनम् आयतनवान् भवति संवत्सरस्यायतनं नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म अस्तु सदा शिवो हिरण्यबाहवे हिरण्यज प्रतिष्ठितः प्रकृतिरेणस्य यः परस्य महेश्वरः साङ्गरपरिवार महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी पोचम्मदेव्यै नमः पादारविन्दयोः वेदोक्त दिव्यसुवर्ण మంత్రపుష్పాంజలిం సమర్పయామి. ఎక్కడ వాళ్ళు అక్కడ ఒక 3 ప్రదక్షిణాలు చేయండి. యథా శరణం నాస్తి త్వమేవ శరణం మమ మాత్కారుణ్య భావేన రక్ష రక్ష జగదీశ్వరీ. ఆత్మ ప్రదక్షిణామి. యస్య స్మృత్యాది నామాప్త్యరవః పూజా క్రియాదిశాం సంపూర్ణాం యాతి సత్యో వందే నమస్సురం. అందరం కూడా అందాం. మంత్రహీనం క్రియాహీనం భక్తిహీనం జగద్గురు యత్పూజితం మయా దేవి పరిపూర్ణం తదస్తు మే అనేన కృత పూజ సహిత హోమేన భగవతి సర్వాత్మిక సర్వం శ్రీ మహాకాళీ మహాలక్ష్మి మహాసరస్వతి స్వరూపిణి పోచమ్మ దేవత ఈశ్వరార్పణమస్తు. మహాకాళీ మహాలక్ష్మి మహాసరస్వతి స్వరూపిణి పోచమ్మ దేవ్యా దివ్య చరణారవిందార్పణమస్తు. జగదంబ విశ్వపాలిని మాతా కీ జగదంబ విశ్వపాలిని మాతా కీ మాతా మహారాజ్ఞీ కీ మాతా మహారాజ్ఞీ కీ పోచమ్మ మాతా కీ
దీపిద్దాం అయ్య గారికి ఏం చేస్తాం చెప్పి చెప్పి అదే నవరత్నాలు నిత్యము పౌడము అమ్మడానికి ఆటోలో తీసుకొని వచ్చినారు. ప్రతి ఒక్కరు విగ్రహ ప్రతిష్టాపన చేసేటప్పుడు అలా చేయవలసిన అవసరం ఉందని అయ్యగారు చెప్తూ ఉన్నాడు. భక్తులందరికీ కానాపురం వాస్తవ్యులందరికీ మరి ఇతర గ్రామాల వారికి ఇక్కడ ఈ గుడి దగ్గర అప్పచెప్పితే అందరూ ప్రత్యక్ష కింద వేయవచ్చు. అందరూ అమ్మవారి కింద వేస్తే వారికి ధనము ధాన్యము పాడి పంట సమస్తం కూడా కలుగుతుంది. అందరూ శక్త్యానుసారం పాటలనే లేదు అన్ని వాళ్ళకు తీసుకురావచ్చు. ఆటోలో అమ్ముతున్నట్టు తీసుకోండి. ఈ మాదిరిగా నేను వెంకటేశ్వర భాగంగా అక్షరాలు నవరత్నాలు రాగి చుక్కలు అయ్యగారు చెప్పినట్టు రేపు బ్యాగులు అదే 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 మాట్లాడుకో ఎవరిని తిప్పుతున్నావు నాన్న? కనిపించారు